विलम्बः जातः। अहमेव प्रथम श्लोकं वदामि। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। अद्यापि मया किञ्चित् शीघ्रमेव गन्तव्यमस्ति। अद्यापि किं मेलनमस्ति। गुरुवासरः तु मम कृते बहु कष्टं भवति। सो तर्हि वयं गतसप्ताहे आगतवन्तः। अष्टमपाठपर्यन्तं पठितवन्तः इति चिन्तयामि किल तत्र। आम्, भविष्यत्कालः भविष्यत्कालविषये पठामः इति आसीत्, स्मरन्ति? तत्र समयविषये आसीत् गत आगामि, तद् गतसप्ताहे एव वयं पठितवन्तः तत्र। आम्, जानन्ति? आम्, तत्र एतावत्पर्यन्तं यत् पठितवन्तः तत्र कोऽपि प्रश्नः प्रथमपाठतः आरभ्य अष्टमपाठपर्यन्तं कोऽपि प्रश्नः अस्ति वा कस्यापि? अस्तु, तर्हि नवमे पाठे भविष्यत्कालः इति भवति। सो भविष्यत्काले भविष्यत्कालमपि पठितवन्तः इति चिन्तयामि। आं महोदय। आमामाम्, इदानीं तत्र यदा अहं गच्छति पठति दृष्टवान्, अवगतवान्। तदपि पठितवन्तः वयम्। अनन्तरं दशमः पाठः तत्। सो तर्हि प्रथमपाठतः नवमपाठपर्यन्तं भवतां तत्र समस्या न, किं वदामि, सन्देहः, प्रश्नः अस्ति वा कस्यापि? अस्ति। सो कृपया पठन्तु तद्। सो दशमे पाठे तु यथा गतसप्ताहे एव प्रायः सूचितवान् आसम्, मुख्यतया तत्र अवशिष्टाः प्रश्नसूचिकाः तत्र भवन्ति। कति इति प्रश्नः भवति चेत् उत्तररूपेण संख्या एव आगच्छति, संख्यानिर्देशः इति वदामः। तत्र विशेषः कः इत्युक्ते, कति इति यदा प्रश्नः भवति सः प्रश्नः सर्वदा बहुवचने भवति। तत्र एकवचने प्रश्नः न भवति एव। कति सन्ति इत्येव तत्र। उत्तरं बहुवचने भवेत्, एकवचने भवेत्, चिन्ता नास्ति, परन्तु प्रश्नः तु सर्वदा बहुवचने भवति इति। अनन्तरं तत्र द्वितीयः अंशः तत्र पञ्च तः आरभ्य एकरीत्या भेदः न भवति तेषु लिङ्गेषु अपि। उदाहरणं, कति पुरुषाः सन्ति इति प्रश्नः, पञ्चपुरुषाः सन्ति इति उत्तरं। कति महिलाः सन्ति स्त्रीलिङ्गे, पञ्चमहिलाः सन्ति, पञ्च इति तत्रापि। पञ्चवाहनानि सन्ति नपुंसकलिङ्गे, क्षम्यतां, कति वाहनानि सन्ति इति नपुंसकलिङ्गे प्रश्नः। कति पञ्चवाहनानि सन्ति इति उत्तरं तत्र। पञ्च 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 इति पुल्लिङ्गे भवतु, स्त्रीलिङ्गे भवतु, नपुंसकलिङ्गे भवतु, उत्तरं पञ्च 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 इति वदामः। ततः आरभ्य अनन्तरं तत्र 19 भवतु, 20 भवतु, 99 भवतु, सर्वत्र समानतया वदामः। इत्युक्ते एकरीत्या तत्र पञ्चतः आरभ्य 19 पर्यन्तं पूर्वमपि अहम् उक्तवान् आसम्, तत्र लिङ्गभेदः अस्ति। यदा वयं पञ्चपुरुषाः सन्ति इति वदामः, पुरुषाः इति पुल्लिङ्गे अस्ति, पञ्च इत्यपि पुल्लिङ्गे भवति। तत्र पञ्चमहिलाः सन्ति इति वदामः, महिलाः इति स्त्रीलिङ्गे अस्ति पदं बहुवचने, पञ्च इत्यपि बहुवचने स्त्रीलिङ्गे भवति। पञ्चवाहनानि सन्ति इति वदामः, वाहनानि इति नपुंसकलिङ्गे, पञ्च इति यत् पदं भवति तदपि नपुंसकलिङ्गे भवति। इत्युक्ते तत्र रूपं समानं त्रिषु लिङ्गेषु, परन्तु लिङ्गं तु लिङ्गभेदः भवति, रूपभेदः नास्ति, तावदेव।
पंच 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 इति। परन्तु पंच पुरुषाः इति सन्ति इति वदामः। पंच इत्यपि पुल्लिङ्गे बहुवचने, पुरुषाः इत्यपि पुल्लिङ्गे बहुवचने तथा भवति। परन्तु 20तः 99 पर्यन्तं तत्र कश्चित् विशेषः। कः विशेषः? तत् पदम् इत्युक्ते 20, 21 तथा यत्किमपि पदं भवतु 99 पर्यन्तं टिल् 99 पर्यन्तं ताः संख्याः सर्वदा एकवचने भवन्ति, स्त्रीलिङ्गे भवन्ति तत्र। सो उदाहरणं 20 तत्रापि एकमेव पदं तत्। उदाहरणं कति पुरुषाः सन्ति? 20 पुरुषाः सन्ति इति वदामः। यदा 20 पुरुषाः सन्ति इति वदामः तत्र पुरुषाः इति लिङ्गं किम्? पुल्लिङ्गं। पुल्लिङ्गे अस्ति। वचनं किम्? बहुवचनं। बहुवचनं। परन्तु 20 इति स्त्रीलिङ्गे अस्ति, एकवचने अस्ति। अस्तु वा? किमर्थं तथा? भाषा तथा अस्ति तावदेव। यू हैव टू जस्ट एक्सेप्ट इट। तथैव 20 महिलाः सन्ति इति वदामः। महिलाः इति किं लिङ्गं? स्त्रीलिङ्गं। किं वचनं? बहुवचनं। हाँ, परन्तु 20 इति एकवचने भवति, स्त्रीलिङ्गे भवति। स्त्रीलिङ्गे एकवचने पुनः तत्र। अस्तु वा? अनन्तरं पुनः 20 वाहनानि सन्ति इति वदामः। वाहनानि इति किं लिङ्गं? किं वचनं? बहुवचनं नपुंसकलिङ्गं। कलिङ्गे भवति। नपुंसकलिङ्गे बहुवचने भवति। परन्तु 20 इति स्त्रीलिङ्गे एकवचने भवति। अस्तु वा? सो विशेषः तत्र। अनन्तरं वयं पठामः तादृशपदान् नियतलिङ्गी इति वदामः। इत्युक्ते लिङ्गकाः इति वदामः। इत्युक्ते ए स्पेसिफिक् लिङ्गम् इस् आल्वेस् देर् तत्र भवति, एकवचने भवति तत्। अस्तु वा? उदाहरणं तत्र विभक्तिविषये अपि उदाहरणं किं वदामः? 20 जनाः आगताः। तत्र तेषु कश्चित् जनः किमपि कृतवान् इति वक्तुम् इच्छामः। तथा किं वदामः? जनानाम् इति अथवा जनेषु इति बहुवचने सप्तमी विभक्तौ भवति। परन्तु 20 तु सर्वदा एकवचने एव भवति किल? तदर्थमेव 20 जनेषु इति वक्तव्यं तत्र। अनन्तरं वयं पठामः तत् सर्वं। भवन्तः यदा S2 मध्ये पठन्ति एतत् सर्वं भवन्तः पठन्ति। सः विशेषः। अस्तु वा? अत्र तु न आवश्यकं परीक्षानिमित्तं, केवलं भवतां विषयज्ञापनार्थम् उक्तवान्। तद् अधिकम् इति चिन्तयन्ति विस्मरन्तु, चिन्ता मास्तु। विस्मरन्ति अपि परीक्षानिमित्तं कापि हानिः नास्ति। अस्तु वा? अनन्तरं तत्र संख्या एकं भवति चेत् तत्र लिङ्गभेदः वयं जानीमः। एकः, एका, एकम् इति लिङ्गानुसारं। द्वे इति भवति चेत् वयं द्वयम् इति योजयामः इति अस्ति। तथैव यदि त्रीणि इति संख्या भवति, अग्रे वयं पठामः, अभ्यासपुस्तके अपि पठितवन्तः। तत्र त्रयः, तिस्रः, त्रीणि इति वयं तत्र अस्ति। अथवा त्रयम् इति यथा द्वयं तथा त्रयमपि योजयितुं शक्नुमः। सो द्वयम् इति यदा योजयामः तत् पदं किं भवति? बालकद्वयम् इति वदामश्चेत् तत्र नपुंसकलिङ्गे एकवचने इति भवति। बालकद्वयम् अस्ति। कति बालकाः सन्ति? बालकद्वयम् अस्ति। संस्कृतवर्गः गोविन्दः, मल्लिकार्जुनः। कति पुरुषाः सन्ति? पुरुषद्वयम् अस्ति इति। कति महिलाः सन्ति? तत्र तु तिस्रः महिलाः सन्ति इति वक्तुं शक्नुमः, अथवा महिला त्रयम् अस्ति इति वक्तुं शक्नुमः। अस्तु वा? द्वयमपि शुद्धं। तद् त्रीणि। तथैव चत्वारि अपि। तत्र तु चत्वारः, चतस्रः, चत्वारि इति त्रिषु लिङ्गेषु भवति। चत्वारः पुरुषाः, चतस्रः महिलाः, चत्वारि वाहनानि।
तद् कति इति विषये अनन्तरं कुतः इति भवति। कुतः इति अहं पूर्वमपि उक्तवान्, स्थानं निर्दिशति। यथा कुत्र इति स्थानं निर्दिशति, कुतः अपि स्थानमेव निर्दिशति। परन्तु तत्र भेदः कः? कुतः इति मूलस्थानं, कुत्र इति प्राप्तिस्थानम्। उदाहरणं, कश्चित् जनः सः बेङ्गळूरुतः मैसूरु नगरं गच्छति। सो सः आरम्भे कुत्र आसीत्? बेङ्गळूरुनगरे आसीत्। सो तदर्थमेव तद् मूलस्थानं। तत्र कुतः बेङ्गळूरुतः गच्छति, कुत्र गच्छति? प्राप्तिस्थानम् इत्युक्ते मैसूरुनगरं सः प्राप्नोति, तर्हि मैसूरुनगरं प्राप्तिस्थानं भवति। कुत्र, तत्र उत्तरं तथा। अस्तु वा? कुतः इति मूलस्थानं, कुत्र इति प्राप्तिस्थानम् इति भवति। सो तत्र पञ्चमी विभक्ति योजनीया, परन्तु पञ्चमी विभक्ति वयं न जानीमः, परन्तु तत्र तः इति योजयामः। रामः रामतः, सीता सीतातः, जानकी जानकीतः, वाहनं वाहनतः। यथा पूर्वं संख्याविषये द्वयमिति वयं योजितवन्तः किल, तथैव तः इति योजयामः। अत्र तत्र तु संख्याविषये द्वयमिति सफिक्स् रूपेण, अत्रापि तथैव तः इति सफिक्स् भवति। रामतः अथवा ग्रामतः, कार्यालयतः तथा, अथवा शालातः, शाला अथवा पाठशाला, नर्तनशाला ततः इति, अथवा तरणशाला हाँ? तरणशाला भवितुमर्हति। सत्यं सत्यम्। अहं तु किञ्चित् इतोपि चिन्तनं कुर्वन् आसम्, तथा आकारान्त स्त्रीलिङ्ग स्थान नामानि कानि इति। एकं तु शाला इति भवति, परन्तु तथैव अन्य पदानि स्युः, इदानीं अहं न स्मरामि। तथैव इति, नदी नदीतः, काशीतः तथा, अयोध्या अयोध्यातः। रामः कुतः आगच्छति? अयोध्यातः आगच्छति तथा। अस्तु वा? अनन्तरं वाहनं वाहनतः इति, नगरं नगरतः तत्र। अनन्तरं तत्र कथमिति प्रश्नः भवति। तत्र तु समीचीनम्, उत्तमं, सुन्दरं, सम्यक्, अवश्यं, मन्दं, उच्चैः, शीघ्रम् इत्यादीनि पदानि वयं तत्र उत्तररूपेण वदामः। तानि क्रियाविशेषणानि भवन्ति इति तत्र अस्ति। क्रियाविशेषणम् इत्युक्ते किं? क्रियाविशेषणम् इत्युक्ते तत्र क्रियापदं भवति किल। क्रियापदम् इत्युक्ते किं? काचित् क्रिया तत्र भवति इति। गच्छति इत्युक्ते तत्र गतिक्रिया अस्ति इति तत्र। तो गतिक्रिया कथं भवति इति एतद् क्रियाविशेषणं दर्शयति। उदाहरणं, युवकः चालयति, युवकः वाहनं शीघ्रं चालयति। सो चालयति, वाहनचालनं या क्रिया अस्ति तद् सः शीघ्रं करोति इति अर्थः। तर्हि तदर्थमेव क्रियाविशेषणम् इति वदामः। सो विशेषणम् इत्युक्ते अन्य नामपदानि यानि भवन्ति तेषां विशेषणम्। उदाहरणम्, उत्तमः बालकः अस्ति इति वदामः। तत्र बालकः इति विशेष्यम्, उत्तमः इति विशेषणं। तद् सामान्यं विशेषणं नामपदानां। परन्तु क्रियापदानां विशेषणं भवति चेत् क्रियाविशेषणम् इति वदामः। अस्तु वा? एतानि पदानि तत्र सुन्दरं, सम्यक् इत्यादिकं तत्र योजयामः। वा? अनन्तरं किमर्थम् इति प्रश्नः। तत्र तु कारणं, किमपि कारणमस्ति, तद् कारणं किं? हेतुः इति अपरं पदं भवति। हेतुः प्रायः अस्माकं भाषायामपि तत् पदं स्यात्, हेतु इति। तत्र प्रायः कन्नड अथवा हिन्दी, तेलुगु इत्यादिषु भाषासु हेतु इति पदं, हेतु नाम कारणम् इति अर्थः। सो उदाहरणं, संस्कृतं पठति,
भवान् मल्लिकार्जुन महोदय, भवान् किमर्थं संस्कृतं पठति? विद्यार्थं संस्कृतं पठामि। अहं ज्ञानार्थं संस्कृतं ज्ञानार्थं। पठामि, विद्यार्थं। कृष्णाञ्जलि भगिनी, भवती किमर्थं संस्कृतं पठति? वेदाः पठितुं सो वेदानाम् अवगमनार्थम्, अवगमनं नाम अंडर्स्टैंडिंग, वेदानाम् अवगमनार्थं संस्कृतं पठति। विद्या भगिनी, भवती किमर्थं संस्कृतं पठति? श्लोकम् अवगतानां संस्कृतं पठति। श्लोकानाम् अवगमनार्थं संस्कृतं पठामि, अवगमनार्थं। सम्यक्। राधा भगिनी, भवती किमर्थं संस्कृतं पठति? संस्कृतेन वक्तुम् इच्छामि, तदर्थम् अहं संस्कृतं पठामि। सम्भाषणाभ्यासार्थं, सम्भाषण अभ्यास अथवा सम्भाषणार्थं संस्कृतं पठामि, तत् उत्तमं। तदेव तत्र किमर्थमिति एवं सर्वे प्रश्नार्थक भवन्ति। अत्र अभ्यासाः ये सन्ति 44, 44, अनन्तरं 45, 46, 47, 48, 49, 50। सो कृपया अस्मिन् सप्ताहे भवन्तः गृहपाठं कुर्वन्तु। मम इदानीं तु अहं विरमामि, यथा उक्तवान् 10:30 मम अन्यत् मेलनम् अस्ति। भवन्तः न विरमन्तु, अत्रैव इत्युक्ते ऐ केन् क्लोस् दि Zoom मीटिंग, बट एट होम भवन्तः किं कुर्वन्तु, spend at least 15 minutes more and do some exercises. अनन्तरमेव भवन्तः अन्यत् किमपि कुर्वन्तु, अस्तु वा? वर्गः समाप्तः, गोविन्दः गतवान्, वर्गः अस्तु इति एवमेव मा कुर्वन्तु, अस्तु वा? यत्र सन्ति तत्रैव भूत्वा 15 मिनिट्स् यावत् समय अभ्यास निमित्तं समयापनं कृत्वा भवन्तः गच्छन्तु, अस्तु वा? महोदय, एकवारं सप्तककारः गानम् एकवारं गायतु महोदय। तदेव किं, कुत्र, कति, कदा, कुतः, कथं, किमर्थं। किं, कुत्र, कति, कदा, कुतः, कथं, किमर्थम्। एषः एव क्रमः। एषः क्रमः अस्माकम् अभ्यासपुस्तके अपि अस्ति, अभ्यासदर्शिन्यामपि अस्ति। अस्तु महोदय, धन्यवादः। अस्तु, मङ्गलश्लोकम् उक्त्वा समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्ति शान्ति शान्तिः। तर्हि पुनः अग्रिमसप्ताहे मिलामः। अनुराधा भगिनी, नमस्ते। नमस्ते। नमस्ते।